ॐ वराहवदनायै नमः ॐ वाराह्यै नमः ॐ वररूपिण्यै नमः ॐ क्रोडाननायै नमः

चक्रिण्ये वों खड्गशूलगदाहस्ताय नमः वों मुसलधारिण्ये वों हालसकादिसमायुक्तायै नमः वों भक्ता

महामायायै नमः ॐ वार्ताल्यै नमः ॐ जगदीश्वर्यै नमः ॐ अन्धे अन्धिन्यै नमः ॐ वो रुन्धेरुन्दिन्य

शत्रुनाशिन्ये नमः वो अष्टभुजायै चतुर्हस्ताय नमः वों उन्मत्तभैरवाङ्कस्ताय नमः पिलोचनाय पञ्चम्यै नमः लोकेश्यै नमः वो नीलमणिप्रभायै नमः अञ्जनाकृप्रतिकाशायै नमः वो सिंहारूढायै नमः वों त्रिलोचनायै नमः वो, वो श्यामलायै नमः परमायै नमः वो मो पेतायै नमः ॐ कपिलायै नमः ॐ कलात्मिकायै नमः ॐ अम्बिकायै नमः ॐ जगद्धारिण्यै उपद्रवनासिन्यै नमः वों सगुनायै नमः निष्कलायै नमः वो विद्यायै नमः वो, वो, वो नित्यायै नमः विश्ववशङ्कर्त्यै नमः वो महारूपायै नमः वो महेश्वर्यै नमः वो महेन्द्रितायै नमः विश्वव्यापिन्यै नमः वों देव्यै नमः वों पशूनाम् अभयं कर्त्यै नमः वो कालिकायै नमः भयदायै नमः वो बलिमांसमहाप्रियायै नमः वो जयभैरव्यै नमः वो कृष्णाङ्गायै नमः श्वरवल्लभायै नमः वो सुधायै स्तुत्यै नमः वो, वो सुरेशान्यै नमः ब्रह्मादिवरदायिन्ये नमः वों स्वरूपिण्यै नमः वो सुराणाम् अभयप्रदायै नमः वो वराहदेहसम्भूतायै नमः श्रोणीवारालसे नमः वो क्रोधिन्ये नमः वों नीलास्यायै नमः वो शुभधाय नमः वों, वों, वों अशुभवारिण्यै नमः वाक्स्तम्भनकारिण्यै नमः वाक्स्तम्भनकारिण्ये शत्रूणां गतिस्तम्भ्ये नमः वो शत्रूणां अक्षिस्तम्भकारिणे शत्रूणां मुखस्तम्भिन्ये नमः ॐ शत्रूणां जिह्वस्तम्भिन्ये नमः ॐ शत्रूणां मतिस्तम्भनकारिण्ये नमः ॐ शत्रूणां निग्रहकारिण्ये नमः ॐ शिष्टानुग्रहकारिण्ये नमः सर्वशत्रुक्षयं सर्वशत्रुक्षयंकर्त्यै नमः वों सर्वशत्रुसाधनकारिण्ये नमः वो सर्वशत्रुविद्वेषकारिण्ये नमः ं भैरवीप्रियायै नमः वों मन्त्रात्मिकायै नमः वों यन्त्ररूपायै नमः वों तन्त्ररूपिण्यै नमः वो वो देवदेव्यै नमः वों श्रेयस्कत्यै नमः वो, वो चिन्तितार्धप्रदायिन्यै नमः भक्ता अलक्ष्मीविनाशिन्यै नमः ॐ सम्पत्प्रदायै नमः वों नमः ॐ बाहुवाराहि वररायै नमः वं भगवत्यै नमः वं ईश्वर्यै नमः वं सर्वराद्यायै नमः वं सर्वमयाये नमः ॐ सर्वलोकात्मिकाये नमः ॐ महिषनासिनाये नमः ॐ बृहद् नमः इति श्रीमहावाराही अष्टोत्तरशतनामावली